नमश्चण्डिकायै ऋषिरुवाच एतत्ते कथितं भूपादेवीमाहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराजा शरणं परमेश्वरीम् आराधिता सैवणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वच श्रुत्वा सुरथः स नराधिपः प्रणिपत्यमहाभागं तं ऋषिं संशितव्रतम् ममत्वेन राज्यापहरणेन च जगामसद्यस्तपसे स च महामुने सन्दर्शनार्थमम्बाजा नदीपुलिनमास्थितः स च वैश्यस्तपस्ते पे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयी अर्हणां च क्रतुस्तस्या पुष्पधूपाग्नितर्पणैः निराहारौ यतात्मानौ तन्मनस्कौ समाहितौ ददतु स्तौ बलिं चैव निजगात्रा सुुक्षितम् एवं समाराधयतोस्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका देव्योवाच यत्प्रार्थ्यते त्वया भूप च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि ते मार्कण्डेय उवाच ततो वव्रेन्द्रपोराज्यमविभ्रं शन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैशस्ततो ज्ञानं वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकं देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको भवान् भुवि भविष्यति वैश्यवर्यत्वयायश्च वरोस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वातयोर्देवी यथाभिलषितं वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्मसमासाद्य सावर्णिर्भविता मनुः इति यथाभिलषितं वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्मसमासाद्य सावर्णिर्भविता मनुः क्लीं ॐ स्वस्तिश्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये सुरथवैश्ययोर्वरप्रदानं नाम त्रयोदशः